प्रधानमन्त्रिणा नरेन्द्रमोदिना रायसीना डायलॉग इत्यस्य षष्ठं संस्करणम् अस्ति समुद्घाटितम्। स्वीये संबोधने प्रधानमन्त्रिणा मोदिना मानवतां केन्द्रीकृत्य वैश्विक व्यवस्था विनिर्माणाय सन्दिष्टम्। प्रधानमन्त्रिणा मोदिना जॉर्डन देशस्य 100तमाय वर्षपूर्त्यवसरे शाह अब्दुल्ला द्वितीयः वर्धापितः। स्वीये सन्देशे प्रधानमन्त्रिणा उक्तं मानवतायाः 100तमाय वर्षपूर्त्यवसरे शाह अब्दुल्ला द्वितीयः वर्धापितः। स्वीये सन्देशे प्रधानमन्त्रिणा उक्तं मानवतायाः समुज्ज्वल भावी जीवनाय उभाभ्यां देशाभ्यां सम्भूय कार्याणि समाधेयानि। अशेषे हि देशे टीकाकरणाभियानं तीव्रगत्या प्रवर्तते। भारतं सम्प्राप्स्यन्ते वैदेशिकानि कोरोना प्रतिरोधि सूच्यौषधानि। नीत्यायोगस्य सदस्यानुसारि सूच्यौषधानि शीघ्रतया अधिगन्तुं प्रवर्तमानप्रक्रियायां नैपुण्यम् आपादितम्। देशे 10 राज्येषु कोविड-19 संक्रमणं वर्तते गभीरावस्थायां। महाराष्ट्रे अद्यारभ्य प्रतिबन्धाः प्रवर्तन्ते। आगामि 15 दिवसेभ्यः राज्येषु 44,000 निषेधाज्ञा प्रवर्तिता। देशे टीकाकरणान्तर्गतं 11 कोटि जनेभ्यः औषधं प्रदत्तम्। पश्चिम बंगाले पंचमचाक्रिक मतदानाय नैर्वाचनिक प्रचारः समेधितः। सर्वाणि राजनैतिक दलानि नैर्वाचनिक प्रचारक्रमे सन्ति संलग्नानि। निर्वाचन आयोगः भाजपा नेतारं राहुल सिन्हाम् आगामि 48 होरावधये प्रतिबन्धितवान्। अपि च क्रीडावार्तासु इंग्लिश क्लब चेल्सी अपि च फ्रेंच दलेन पेरिस सेंट जर्मेन इत्यनेन च चैंपियंस लीग स्पर्धामालिकायाः उपान्त्यचक्रे स्थानम् अधिगतम्। चेल्सी दलेन एफसी पोर्तो 1 विरुध्य 2 अंकाभ्यां पराजितम्। अभिवादे, अहमस्मि मुकुलः द्विवेदी। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणे अस्मिन्। अथ वार्ताः विशदीकृताः। यह प्रभृति एप्रिल मासस्य 16 दिनाङ्कं यावत् प्रवर्तमानस्य भूराजनैतिक विषय संबद्ध भारतस्य प्रमुख वैश्विक सम्मेलनस्य रायसीना संवादस्य षष्ठ संस्करणस्य प्रारम्भः जातः। अस्मिन् चतुर्दिवसीय आयोजने 50 देशानां सार्धैकशत वक्तारः भागं भजन्ति। अस्य संवादस्य विषयः अस्ति वायरल वर्ल्ड आउटब्रेक आउटलायर्स एंड आउट ऑफ कंट्रोल इति। प्रधानमन्त्रिणा सम्मेलनस्य उद्घाटनं सत्रं संबोधितं। तेन उद्घुष्टं यत् कोरोना महामारी अस्याः प्रभावाश्च वैश्विक नेतॄणां समक्षे वैश्विक व्यवस्थां मानसिकतां च पुनः स्थापयितुम् उत्कृष्टावसरं प्रदत्तवन्तः। दृश्यश्रव्य परान्तर्जालीय माध्यमेन संबोधयता प्रधानमन्त्रिणा कथितं यत् कोरोना कारणात् विश्वं परिवर्तनशीलं वर्तते, तथा च विश्वं कोरोना महामारीं सम्मुखीकर्तुं पूर्णरूपेण सज्जितं नासीत्। It is not too late even now. The mistakes and misdeeds of the past 7 decades need not constrain our thinking for the future. The COVID-19 pandemic has presented us an opportunity to reshape the world order, to reorient our thinking. We must create systems that addresses the problems of today and challenges of tomorrow. प्रधानमन्त्रिणा इदमपि कथितं यत् द्वयोः विश्वयोः अनन्तरं या वैश्विक व्यवस्था अस्मत् समक्षे आगता सा विश्वं तृतीय विश्वयुद्धात् संरक्षणार्थं प्रयत्नशीला वर्तते। पुनश्च वैश्विक नेतृभिः तेषु विषयेषु विचारः करणीयः यैः मानवता प्रभाविता भवति। All the governments of the world at all levels are trying to contain and control this pandemic. Why did it come to this? Is it perhaps because in the race of economic development, the concern for welfare of humanity has been left behind? Is it perhaps because in the age of competition, the spirit of cooperation has been forgotten?
दृश्यश्रव्यपरान्तर्जालीय माध्यमेन आयोजिते अस्मिन् संवादे विदेशमन्त्रिणा डॉक्टर एस जयशंकरेण अपि भागः गृहीतः। तेन सकलेपि विश्वे कोरोना सूच्यौषधस्य व्यवस्थायाः कृते भारतं प्रशंसितम्। Even before the pandemic, I mean, if you look in terms of humanitarian assistance, whether it was an earthquake in Nepal or a civil war in Yemen or a cyclone in Mozambique or a typhoon in Fiji or a mudslide in Sri Lanka, or whether it is, taking the Paris agenda forward through, initiatives like the International Solar Alliance, or how to respond collectively towards disaster resilience. So there are very practical ways by which we have demonstrated our belief in the world as a family. प्रधानमन्त्रिणा नरेन्द्र मोदिना रायसीना डायलॉग इत्यस्य 6ठं संस्करणं समुद्घाटितम्। स्वीय संबोधने प्रधानमन्त्रिणा मोदिना मानवतां केन्द्रीकृत्य वैश्विक व्यवस्था विनिर्माणाय सन्दिष्टम्। प्रधानमन्त्रिणा जॉर्डन वैश्विक सन्तुलनस्य प्रतीकत्वेन उररीकृतः। श्रीमोदिना शाह अब्दुल्ला द्वितीयस्य नेतृत्वः अरि प्रशंसितः। शाह अब्दुल्ला इत्यस्य नेतृत्वे जॉर्डन स्थायी विकासाय समावेशी विकासाय च साफल्येन अग्रे वरिवर्धितः। केन्द्र प्रशासनेन कथितं यत् देशे कोविड-19 सूच्यौषधस्य अल्पता न वर्तते, अपितु राज्येषु एतस्य व्यवस्थित प्रबन्धनस्य समस्या वर्तते। केन्द्रीय स्वास्थ्य मन्त्रालयस्य सचिवेन राजेश भूषणेन राज्यानि याचितानि यत् तैः विभिन्नापूर्ति शृङ्खलासु सूच्यौषधस्य उपलब्धतायाः समीक्षा करणीया, आवश्यकतानुगुणम् आपूर्तेः उचित व्यवस्था अपि करणीया। केन्द्र प्रशासनेन अधुना पर्यन्तं राज्येभ्यः केन्द्रशासित प्रदेशेभ्यश्च 13 कोट्यधिकानि सूच्यौषधानि सुलभायतानि। स्वास्थ्य सचिवेन प्रवर्धित कोरोना संक्रमण चिंता प्रकटयिता उद्घुष्टं यत् 53 केन्द्रीय दलानि कोरोना संक्रांत क्षेत्रेषु प्रेषितानि। एतानि दलानि संक्रमणम् अवरोद्धुं राज्यानां साहाय्यं कुर्वन्ति। राज्यों के पास जो उपलब्धता है, unutilized doses available with the states and union territories, उसकी संख्या 1,67,20,000 से अधिक। So that means that today as we talk to you 1,67,20,000 plus doses are available with states and UTs for administration। इस माह में यानी अभी से लेकर अप्रैल माह के अंत तक जो सप्लाई राज्य सरकारों को और संघ शासित क्षेत्रों को प्राप्त होगी वो 2,01,00,000। जो सप्लाई राज्य सरकारों को और संघ शासित क्षेत्रों को प्राप्त होगी वो 2,01,22,960 डोजेस की है। तो इससे ये स्पष्ट होता है कि समस्या बेहतर प्लानिंग की है, समस्या डोजेस के अभाव की नहीं है। नीति आयोगस्य सदस्यः डॉक्टर वी.के. पॉल इत्यमुना उद्घुष्टं यत् अन्यदेशीयानि कोरोना प्रतिरोधि सूच्यौषधानि अपि भारतेन सम्प्राप्स्यन्ते। प्रवर्तमानप्रक्रियायां नैयून्यम् आपादितं, येन हि शीघ्रमेव सूच्यौषधानि भारतं प्रति समागमिष्यन्ति। एकतः परीक्षणं विधास्यते, अपरतः टीकाकरणम् अपि प्रचलिष्यते। अनेन अमेरिकायाः फाइजर, मॉडर्ना, जॉनसन एंड जॉनसन इत्येतानि सूच्यौषधानि अपि भारतम् आगन्तुं शक्ष्यन्ति। बाहर के जो विदेश में बने हुए वैक्सीन हैं, अगर उनको यूएस के रेगुलेटर ने, यूके के रेगुलेटर ने, ईयू के रेगुलेटर ने और जापान के रेगुलेटर ने अप्रूव किया है या डब्ल्यूएचओ की इमरजेंसी यूज ऑथराइजेशन लिस्ट में इंक्लूड हो गया है, देन दैट और दोज वैक्सीन्स आर अप्रूव्ड फॉर यूज इन इंडिया। A prior precondition of a clinical trial will not be applicable, and this is a provision for COVID-19 vaccines only under the special circumstances of the day of the pandemic related urgency that is prevailing in the country. भारते जवीयस्य गत्या कोरोना रोग प्रतिरोधाय निर्णायक संघर्षाय च टीकाकरणाभियानं प्रवर्तमानम् अस्ति। लब्धसूचनानुसारं टीकाकरणानि 11 कोटिरप्यधिकानि अभवत्।
टीकोत्सवान्तर्गतं विगत 3 दिवसेषु 1 कोटिसंख्याकानि सूच्यौषधानि प्रदत्तानि। महाराष्ट्रे कोरोना संक्रमणस्य विवर्धिते सति काठोर्येण प्रतिबन्धाः प्रवर्तिताः। राज्ये रात्रौ 8 वादनादारभ्य सञ्चारारोधः प्रवर्तितः। तत्रत्य मुख्यमन्त्रिणा एतद् उद्घोषितं यत् रोधः अयम् आगामि 15 दिनानि यावत् प्रवर्तयिष्यते। अस्मिन् अवधौ आवश्यकसेवाः यथावस्थमेव स्थास्यन्ति। सम्पूर्णे अपि राज्ये 44% निषेधाज्ञा अस्ति प्रवर्तिता। सार्वजनिक परिवहन सेवासु बस ट्रेन विमान सेवाः यथावस्थमेव स्थास्यन्ति। आवश्यकसेवाः अतिरिच्य सर्वाणि आपणानि, विपण्यः, विश्रामालयाः, व्यायामशालाः, क्रीडालयाश्च पिनद्धाः। धार्मिक स्थलानि, विद्यालयाः, महाविद्यालयाः, निजीसंस्थानानि समेत्य अन्यानि आपणानि मे मासस्य प्रथम दिनाङ्कं यावत् पिहितानि सन्ति। फ्रांस देशीयः विदेशमन्त्री जियां वेस् ली द्रियां 5 दिवसीय भारतयात्रायां वर्तते। स्वयात्रायां प्रथमे दिवसे असौ विदेशमन्त्रिणा डॉक्टर एस जयशंकरेण सह मेलनम् अकरोत्। नेतृद्वयोर्मध्ये द्विपक्षीय क्षेत्रीय परस्पर हितसम्बद्धविषयेषु परिचर्चा जाता। भारत फ्रांसयोर्मध्ये गतशताब्दस्य 98तमवर्षात् रणनीतिक सहभागिता अस्ति। अस्मिन्नवधौ नियमितरूपेण उच्चस्तरीय विचारविमर्शः, विभिन्नक्षेत्रेषु सहयोगश्च वरिवर्धितः। फ्रांस देशस्य विदेशमन्त्रिणः अस्याः यात्रायाः अनन्तरं व्यापार, रक्षा, जलवायु, प्रवासन, आवागमन, शिक्षा, स्वास्थ्यक्षेत्रेषु सहयोगः वर्धिष्यते इति आकल्यते। पश्चिम बंगाले प्रवर्तमाने विधानसभा निर्वाचने आचारसंहितोल्लंघनं समालक्ष्य निर्वाचनायोगः काठोर्यं सन्धारयति। भाजपा नेता राहुल सिंहः अपि 48 होरावधये नैर्वाचनिक प्रचारस्य प्रतिबन्धितः। अधुना असौ एप्रिल मासस्य 15 दिनाङ्के मध्याह्ने 12 वादनं यावत् निर्वाचनप्रचारं कर्तुम् अक्षमो जातः। अवधेयास्पदं वर्तते यत् आयोगेन इदं काठोर्यं स्वतः संज्ञानक्रमे अनुष्ठितं। सममेव आयोग्यः पश्चिम बंगाल प्रदेशीयाध्यक्षं दिलीप घोषम् अपि पत्रमाध्यमेन पृष्टवान्। असौ आपत्तिजनकभाषणाय समाक्षिप्तो वर्तते। भाजपा प्रदेशाध्यक्षं विरुध्य तृणमूलदलेन आपत्ति पञ्जीकारिता आसीत्। अपरतः दिलीप घोषः ममतायाः विरोधं न्यकृतं। सः उक्तवान् यत् एतत् हि अव्यवस्था प्रसारणमात्रं प्रयासो वर्तते। अपि च संवैधानिक संस्थानानि विरुध्य एकस्य मुख्यमन्त्रिणः एतादृशी राजनीतिः नास्ति स्वीकार्या। पश्चिम बंगाल विधानसभा निर्वाचनस्य पञ्चमचाक्रिक मतदानाय सर्वाणि राजनीतिकदलानि नैर्वाचनिक जनसभासु सर्वात्मना प्रयतन्ते। अस्मिन्नेव क्रमे केन्द्रीय गृहमन्त्री भाजपा दलस्य च वरिष्ठनेता अमित शाह पश्चिम बंगाले जनसभात्रयं समबोधयत्। एकं मार्गप्रदर्शनं च अकरोत्। प्रथमम् असौ दार्जिलिंग नैर्वाचनिकक्षेत्रे निर्वाचनिकसभां समबोधयत्। श्री अमित शाह आक्षिप्तवान् यत् स्वतन्त्रतायाः प्राप्त्यन्तरं कांग्रेस, कम्युनिस्ट, टीएमसी दलानि दार्जिलिंग क्षेत्रस्य विकासकार्याणि अवरोधयन्। सः नागराकाटा जनसभायां राज्ये अवैधप्रवेशविषयम् उद्तोलयत्। अपरतः भाजपादलाध्यक्ष जगत प्रकाश नड्डा अपि यः पश्चिम बंगाले तीव्रगत्या नैर्वाचनिक प्रचारं विहितवान्। सः नदिया, वर्धमान, कटवा चेति क्षेत्रेषु मार्गप्रदर्शनं कृतवान्। निर्वाचनायोगस्य प्रतिबन्धानन्तरं तृणमूलदलाध्यक्षा ममता बनर्जी बरासात् इत्यत्र जनसभां सम्बोधितवती। अशेषे हि देशे अद्य भारतस्य संविधान निर्मातुः बाबा साहेब डॉक्टर भीमराव अम्बेडकरस्य जन्मजयन्ती हर्षोल्लासेन आमान्यते। डॉक्टर भीमरावः अत्यन्तजनानां कल्याणाय स्वीयं जीवनं समर्पयत्। सः शैक्षिक जगति महिलानां योगदानाय अपि समाजं प्रेरयत्। प्रधानमन्त्रिणा मोदिना तदीय जन्मदिवसं टीकोत्सवेन आमानयितुम् अस्ति समादिष्टम्। डॉक्टर भीमराव अम्बेडकरस्य जन्मजयन्त्यवसरे कृतज्ञराष्ट्रं तस्मै प्रणामाञ्जलिं समर्पयति। वार्ता संस्करणम् एतत् सम्पद्यते। अधुना अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्। दवाई भी कड़ाई भी का मंत्र लिए